मध्यमा या मध्यमा मध्यमा या मध्यमा विश्वकर्मन् विश्वकर्मन् मध्यमा या मध्यमा विश्वकर्मन् मध्यमा विश्वकर्मन् विश्वकर्मन् मध्यमा मध्यमा विश्वकर्मन् नुतोत विश्वकर्मन् मध्यमा मध्यमा विश्वकर्मन् नुता विश्वकर्मन् नुतोत विश्वकर्मन् विश्वकर्मन् नुदेवे मोद विश्वकर्मन् विश्वकर्मन् नुदेमा विश्वकर्मन्निधि विश्वकर्मन् उदेवे मोदोदेमा इमे धीमा शिक्षा सखेभ्यः सखेभ्यः शिक्षा सखेभ्यो हविषि हविषि सखेभ्यः शिक्षा सखेभ्यो हविषि सखेभ्यो हविषि हविषि सखेभ्यः सखेभ्यो हविषि स्वधावः स्वधावो हविषि सखेभ्यः सखेभ्यो हविषि स्वधावः सखेभ्य इति सखीभ्यः हविषि स्वधावः स्वधावो हविषि हविषि स्वधावः स्वयज्ञः स्वयज्ञः स्वधावो हविषि हविषि स्वधावः स्वयम् स्वधावः स्वयज्ञः स्वयज्ञः स्वधावः स्वधावः स्वयञ्यजस्व यजस्व स्वयज्ञः स्वधावः स्वधावः स्वयञ्यजस्व स्वधाव इति स्वधावः स्वयञ्यजस्व यजस्व स्वयज्ञः स्वयञ्यजस्व तन्वन् तन्वय्यजस्व स्वयज्ञः स्वयञ्यजस्व तन्वम् यजस्व तन्वन् तन्वय्यजस्व यजस्व तन्वम् वृधानो वृधानस्तन्वय् यजस्व यजस्व तन्वम् वृधानः तन्वम् वृधानो वृधानस्तन्वन् तन्वम् वृधानः वृधान इति वृधानः चक्षुषः पिता पिता चक्षुषश्चक्षुषः पिता मनसा मनसा पिता चक्षुषश्चक्षुषः पिता मनसा पिता मनसा मनसा पिता पिता मनसा हि मनसा पिता पिता मनसा हि मनसा मनसा हि धीरो धीरो हि मनसा मनसा हि धीरः हि धीरो धीरो हि धीरो घृतम् घृतम् धीरो हि धीरो घृतम् धीरो घृतम् घृतम् धीरो धीरो घृतमेने एने घृतम् धीरो धीरो घृतमेने घृतमेने एने घृतम् घृतमेने अजनद जनदेने घृतम् घृतमेने अजनद एने अजनद जनदेने एने अजनद नमाने नमाने अजनदे